सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। मंगलम कुर्मः। ओम एनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। पारायणं कुर्मः। अथ शिक्षां प्रवक्ष्यामि पाणिनीयं मतं यथा शास्त्रानुपूर्वं तद्विद्यात् यथोक्तं लोकवेदयोः प्रसिद्धमपि शब्दार्थम् अविज्ञातमबुद्धिभिः पुनर्व्यक्तीकरिष्यामि वाच उच्चारणे विधिम्। त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाश्शम्भुमते मताः प्राकृते संस्कृते चापि स्वयं प्रोक्तः स्वयं भुवा स्वरा विंशतिरेकश्च स्पर्शानां पञ्चविंशतिः यादयश्च स्मृता ह्यष्टौ चत्वारश्च यमाः स्मृताः अनुस्वारो विसर्गश्च कः पौ चापि पराश्रितौ दुःस्पृष्टश्चेति विज्ञेयो दृकारः प्लुत एव सः आत्मा बुद्ध्या समित्यार्थान् मनो युङ्क्ते विवक्षया मनः कायाग्निमाहन्ति सप्रेरयति मारुतम् मारुतस्तूरसी चरन् मन्द्रं जनयति स्वरम् प्रातः सवनयोगं तं छन्दो गायत्रमाश्रितम् कण्ठे माध्यन्दिनयुगम् मध्यमं त्रष्टुभानुगम् तारं तार्तीयसवनम् शीर्षण्यं जागतानुगम् सोदीर्णो मूर्ध्न्यविहतो वक्रमापद्यमारुतः वर्णाञ्जनयते तेषान् विभागः पञ्चधा स्मृतः स्वरतः कालतः स्थानात् प्रयत्नादनुप्रदानतः इति वर्णविदः प्राहुः निपुणं तन्निबोधत उदात्तानुदात्तश्च स्वरितश्च स्वरास्त्रयः ह्रस्वो दीर्घः प्लुत इति कालतो नियमा अचि उदात्ते निषादगान्धारौ अनुदात्त ऋषभधैवतौ और उदात्ते निषादगान्धारावनुदात्त ऋषभधैवतौ स्वरित प्रभवा हेते षड्ज मध्यम पंचमाः अष्टौ स्थानानि वर्णानाम् उरः कण्ठः शिरस्तथा जिह्वामूलं च दन्ताश्च नासिकोष्ठौ च तालु च। हाँ, त्रयोदश श्लोक पर्यन्तम् अस्माभिः अधीतं। तत्र संक्षेपेण पाणिनीय शिक्षां प्रवक्ष्यामि इति प्रतिज्ञावाक्यम् आसीत्। किमर्थम् इति चेत् तत्र बहवः सन्ति अविज्ञातं शब्दार्थम् अविज्ञातम् अबुद्धिभिः ये अबुद्धिनः सन्ति तैः कदाचित् शब्दार्थः सम्यक्तया न अवगतः इति कृत्वा अहं पुनः व्यक्तीकरिष्यामि इति प्रतिज्ञां पाणिनिवर्यः कृतवान्। ततः वर्णानां परिचयः दातुं सः स्वकीयं मतं न उपस्थाप्य साक्षात् शिवः वर्णविषये किं वदति
इति उक्तवान्। त्रिषष्टिश्चतुष्षष्टि वा तत्र त्रिषष्टिः नाम 63 अथवा चतुष्षष्टिः नाम अत्र षष्टिः अत्र षकारः मिसिङ्ग् आसीत् खलु यत्र यत्र यत् मिसिङ्ग् दृश्यते तद् वक्तव्यं चतुष्षष्टिर्वा इति वर्णानां संख्या शम्भुमते अस्ति इति उक्त्वा स्वयंभुवा अपि साक्षात् ब्रह्म देवः अपि अस्मिन् विषये समानामेव संख्यां प्रतिपादयति मम मतम् अपि समानम् इति उक्तवान्। तत्र पुनः के वर्णाः कति इति उक्त्वा के ते वर्णाः भवन्ति तद्विषये स्वराः विंशतिरेकश्च नाम 21 स्वरस् आर् देर् vowels are there. स्पर्शाणां पंचविंशतिः 25 पंचविंशति नाम 25 स्पर्श वर्ण क से लेकर के म तक कादयो मावसाना स्पर्शाः इति यादयः च अष्टौ स्मृताः यरलव शशसः इति यादयः अष्टा इति उक्तम्। चत्वारश्च यमाः स्मृताः यमाः चत्वारः ku khu gu ghu they are called yamaha in Vedic vyakaranam. The ku khu gu ghu with anunasikas are called yamaha. Then anuswarah visargah as चापि पराश्रितो नाम जिह्वामूलीय उपध्मानीय पुनश्च दुष्पृष्टः यकारः पुनः लृकार कदाचित् प्युत अपि भवति इति संपूर्ण संख्या वर्ण संख्या अत्र चतुर्थे तथा पंचमे परिगणिताः। 63 अथवा 63 अथवा 64 along with प्युत विकार there would be 64 vowels. So up to this the varna sankhya was counted. Then वर्ण उच्चारण प्रकारः अधुना उच्यते। कथं वर्णः उच्यते इति आत्मा बुद्ध्या समेत्यर्थान् मनः युङ्क्ते विवक्षया मनः कायग्निमाहन्ति सप्रेरयति मारुतम् इत्यादिकं सर्वम् उक्तं। नाम कथं ध्वनिः बहिः आयाति तस्य कृते कश्चन जीवः अथवा कर्ता यः वक्ता वर्तते सः किञ्चित् वक्तुम् इच्छति विवक्षया तस्य किञ्चित् वक्तुम् इच्छति तदा सः तस्य बुद्धिः मनं प्रेरयति मनः कायाग्निं जनयति कायाग्निः वायुं प्रेरयति सः वायुः त्रिस्थानं प्रति गच्छति कुत्र कुत्र उरः कंठ शिरः यदा सः वायुः उरस्थानीयः भवति तदा सः मन्द्रं स्वरं जनयति यदा सः एव वायुः सः एव प्राणवायुः यदा कंठस्थाने आगच्छति कंठस्थानात् साक्षात् मुखात् बहिर् आयाति तदा सः मध्यमं स्वरं निष्पादयति इति उक्तं। पुनः यदि दूरस्थः कश्चन व्यक्तिः वर्तते तेन सह यदि भाषणं क्रियते अथवा तं किञ्चित् बोधयितुं वयं वदामः तदा अस्माकं सह एव ध्वनिः साक्षात् शिरः गच्छति शिरसि गत्वा पुनः मुखेन बहिर् आयाति तदा सः कीदृशं स्वरं जनयति तारं स्वरं जनयति इति सर्वम् उक्तं। मन्द्रस्वर कथं भवति यदा प्रातःकाले गायत्री श्रवणं कुर्मः गायत्री यज्ञं कुर्मः जपं कुर्मः तादृक् मन्द्रं स्वरं भवति। त्रष्टुभानुगं मध्यमं भवति जागतानुगं शीर्षण्यं सायंकालीनः स्वरः भवति इत्यादिकं सर्वं अष्टमे श्लोके तथा नवमे श्लोके अपि उक्तं। नवम श्लोकस्य उत्तरार्ध वर्तते वर्णान् जनयते तेषां विभागः पंचधा स्मृतः तेषां वर्णानां विभागः पंचधा वर्तते इति उक्तं। पंचधा सः कीदृशः उच्यते स्वरतः कालतः स्थानात् प्रयत्नात् अनुप्रदानतः इति पंच प्रकारः। प्रथमः स्वरतः द्वितीयः कालतः तृतीयः स्थानात् चतुर्थः प्रयत्नात् पंचमः अनुप्रदानतः नाम बाह्य प्रयत्नतः इति सर्वम् उक्तम्। इति वर्णविदः प्राहुः निपुणं तन्निबोधत सर्वे यूयं तन् निपुणं निबोधत स्पष्टं निबोधत स्पष्टतया ज्ञातव्यः इत्यर्थः। अधुना स्वरतः उच्यते उदात्तानुदात्तश्च स्वरितश्च स्वराः
त्रयः स्वराणां स्वरतः भेदाः त्रयः वर्तन्ते उदात्त अनुदात्त स्वरित इति प्रकारत्रयम् कालतः द्रष्टव्यं चेत् स्वर विषयकं ह्रस्वस्वरः दीर्घस्वरः प्लुतस्वरः इति पुनश्च ज्ञातुं शक्यते चेत् स्वरतः कालतः जातम् अधुना अयम् अच् अच् नाम स्वराः तेषां पुनः संगीतशास्त्रं प्रति यदि नयामः संगीतशास्त्रे तत्र सा रे ग म प ध नि सा इति प्रकारं भवति सा रे ग म प ध नि इति सप्तस्वराः भवन्ति ततः सप्तस्वरेषु अपि उदात्तः कः अनुदात्तः कः स्वरितः कः तस्य गणना अत्र दीयते गतकक्षायाम् अस्माभिः सम्यक्तया ज्ञातम् उदात्ते निषाद गान्धारौ नि तथा ग नि स्वरः ग स्वरः उदात्तः इति उक्तम् अनुदात्तः ऋषभ धैवत रे सा रे सः रकारः भवति खलु रे सः प्लस ध्व एतत् स्वरद्वयं तस्य अनुदात्तः इति पुनश्च स्वरित प्रभवा हेते षड्ज मध्यम पंचमाः नाम सा रे ग म ध सा रे ग म प षड्ज नाम सा मध्यम नाम म तथा पंचम नाम प एतेषां स्वरित एते स्वरित प्रभवाः स्वरितस्य साहाय्येन एते निर्मीयन्ते प्रभवन्ति इति अर्थः उदात्तात् उत्पन्ना निषाद गान्धार अनुदात्तात् प्रभवन्ति प्रभवतः ऋषभधैवतः अथवा ऋषभः धैवतः ऋषभधैवतौ इति अपि वक्तुं शक्यते स्वरित प्रभवा के इति चेत् षड्ज सा मध्यम म पंचम प इति सर्वं ज्ञातम् येषां संगीतशास्त्रस्य अभ्यासो वर्तते ते एतद् ज्ञातुं पारयन्ति सम्यक्तया अस्माकं तु नास्ति इति कृत्वा वयम् अग्रे सरामः अष्ट उच्चारणस्थानानि अधुना उच्चारस्थानविषयकः प्रकारः उच्यते अष्टौ स्थानानि वर्णानाम् उरः कण्ठः शिरः तथा जिह्वामूलं च दन्ताश्च नासिका ओष्ठौ च तालु च अधुना तत्र गणना कर्तव्या उरः कण्ठः शिरः जिह्वामूलं दन्ताः नासिका ओष्ठौ तालु अष्टौ स्थानानि संजातानि वर्णानाम् उच्चार सर्वेषां वर्णानाम् उच्चारणम् एतेषु कश्चित् स्थानतः भवति इति ज्ञातव्यम् अधुना एतावता गतकक्षायाम् अस्माभिः अधीतं यदि प्रश्नाः एतासु श्लोकेषु सन्ति एतेषु श्लोकेषु सन्ति चेत् प्रष्टव्याः नो चेत् वयम् अग्रे गन्तुं शक्नुमः सन्ति वा प्रश्नाः जी one quick question sir so this jiva mulyam we take as a sthan and then we have upadmaniya so that will be oshtho न ओष्ठौ भिन्नं पुनश्च उपध्मानीय किंचित भिन्नं तत्र किंचित किंचित भेदम् अहं अग्रे एव क्लियर् स्पष्टं भविष्यति चिन्ता नास्ति जी थैंक यू उपध्मानीयः केवलं विसर्गः भवति यस्य पुरतः पकारः पकारः आयाति अन्यथा पकारस्य अपि ओष्ठ इति एव संज्ञा थैंक यू चेत् अधुना अष्टस्थानानि परिगणितानि तत्र इमानि स्थानानि जातानि अग्रिमः श्लोकः अधुना प्रथमम् उक्तं खलु अष्टौ स्थानानि वर्णानाम् उरः कण्ठः शिरस्तथा इत्यादिकं स्थानानि उक्त्वा अधुना विसर्गः यः भवति खलु विसर्गविषये किञ्चित् तत्र विसर्गस्य गतिः उच्यते विसर्गस्य गतिः विसर्गस्य कृते अस्मिन् श्लोके उष्मा इति शब्दः प्रयुक्तः उष्मा नाम विसर्गः एतद् मनसि निधाय अग्रिमं श्लोकं पठामः ओभाविवृत्तिश्च
शशसा रेफ एव च जिह्वामूलम् उपध्मा च अथवा जिह्वामूलमुपध्मा च गतिरष्टविधोष्मनः। पुनः एकदा पठामि। ओभावश्च विवृत्तिश्च शशसा रेफ एव च जिह्वामूलमुपध्मा च गतिरष्टविधोष्मनः। पदच्छेदः इति वक्तव्यम्। ओभावः च विवृत्तिः च शशसाः रेफः एव च जिह्वामूलम् उपध्मा च गतिः अष्टविधा ऊष्मनः। ऊष्मनः नाम विसर्गस्य गतिः अष्टधा अथवा अष्टविधा इति ज्ञातव्यम्। मुख्या पंक्तिका ऊष्मनः अथवा विसर्गस्य अष्टविधा गतिः भवति इति वाक्यम्। अष्टविधा कथम् इति चेत् ओभावः विवृत्तिः श श स रेफ जिह्वामूलम् उपध्मा इति अष्टविधा गतिः। ज्ञातम् अग्रे स्पष्टं भविष्यति। विसर्गस्य परिवर्तनं भवति। उदाहरणं शिवः अर्चः। शिवः अर्चः अत्र वकार उत्तर अकारात् परं विसर्गः वर्तते। शिवः इत्यत्र वकारात् परं विसर्गः अस्ति। तस्य विसर्गस्य ओभावः भवति। कथं भवति? संधि प्रकरणं वयं सम्यक्तया लघुसिद्धान्तकौमुद्यां पठितवन्तः इति कृत्वा पुनः तस्य विवरणं नावश्यकं। साक्षात् सूत्रं निर्दिश्य अहम् अग्रे गच्छामि। अतोरोरप्लुताद प्लुते इति सूत्रेण विसर्गस्य उकारः भवति। उकारो भूत्वा पुनः गुणादेशम् इत्यादिकं कृत्वा शिवो इति रूपं भवति। शिवो तत्र विसर्गस्य प्रथमा गतिका ओभावः। विसर्गस्य ओ भवति इति प्रथमा गतिः। तथैव अन्यद् उदाहरणं वर्तते शिवो वन्द्यः इति। तत्र हशिच इति सूत्रस्य सहाय्येन विसर्गस्य उकारः अकार गत वकार उत्तर अकारः पुनश्च उ इति मिलित्वा तत्र गुणादेशो भूत्वा शिवो इति रूपं भवति। विसर्गस्य ओ भवति नाम ऊष्मणः ओभावः। ऊष्मणः नाम विसर्गस्य ओभाव इति प्रथमा गतिः ज्ञाता। अधुना द्वितीया गतिः विवृत्तिः। विवृत्तिः नाम लोपः, विसर्गस्य लोपः। अत्र विवृत्ति शब्देन लोपः इति स्वीकर्तव्यः। विवृत्तिः नाम किं? स्वरद्वयस्य सहवर्तिता चेत् तस्य विसर्गस्य लोपः भवति। उदाहरणं किं? रामः आयाति। रामः आयाति अत्र रामः इत्यत्र विसर्गः वर्तते। विसर्गात् पूर्वम् अकारः वर्तते, विसर्गात् परम् आकारः वर्तते। तत्र भू बहु अभू अपूर्वस्य लोपः इत्यनेन इति सूत्रस्य सहाय्येन तत्र किं भवति? विसर्गस्य लोपः भवति। लोपो कृत्वा राम आयाति इति रूपम् अवशिष्यते। नाम किं? विवृत्तिः नाम विसर्गस्य यदा विसर्ग यदा स्वरद्वयोः मध्ये भवति अथवा द्वयोः स्वरयोः मध्ये यदा विसर्गः भवति तदा विसर्गस्य नियमानुसारं लोपः भवति। सः लोपः एव विवृत्तिशब्देन अत्र कथ्यते। सा एका विसर्गस्य गति। विसर्गस्य लोपः इति विसर्गस्य एका गति इति द्वितीयः प्रकारः। कदाचित् विसर्गस्य शकारः भवति। रामः चिनोति। When visarga is followed by ch or cha, it changes into sh. Okay, तृतीया गति विसर्गस्य शकारः। विसर्गस्य शकारः इति चतुर्था गति। यदा when visarga is followed by ta or th, visarga changes into मूर्धन्य sh. Also when visarga is followed by sh, मूर्धन्य sh, visarga optionally changes into sh. That is also another rule. So fourth gati
Okay, visarga changes into murdhanya shakar. Visarga also changes into sakar when it is followed by ta, tha, or sakshat sa. Visarga changes into sa, like santah, taranti, santah. अत्र सन् सन्तौ सन्तः इति शब्दः स्वीकर्तुं शक्यते। शत्रुप्रत्ययान्तरूपं कृत्वा अत्र वक्तुं शक्यते सन्तः तरन्ति सन्तस्तरन्ति, अथवा अन्यदपि साधव तत्र किं वक्तुं शक्यते साधवस्तरन्ति। लेट्स टेक साधु शब्द, मेनी एग्जांपल्स यू कैन फाइंड। विसर्ग चेंजेस इनटू र, रेफ, र इज इक्वल टू रेफ। हरिः गच्छति, हरिः गच्छति, विसर्ग changes into ra, ra goes on the top of next letter, it depends again. हरिः गच्छति, हरि गच्छति, गुरुर ब्रह्मा गुरुर विष्णुर प्रसिद्धः श्लोकः, तत्र विसर्गस्य रकारः भवति। पुनश्च जिह्वामूलीयः इति अपरा गति, यदा विसर्गात् परं यदि क ख इति वर्ण द्वयं भवति, नाम एकं वर्णम्, एतयोः एकं वर्णं भवति, एताभ्याम् एकं वर्णं, एकः वर्णः अग्रे भवति चेत् सः विसर्गः जिह्वामूलीयः भवति। उदाहरणं किं, रामः करोति, अत्र विसर्गात् परं ककारः वर्तते इति कृत्वा सः विसर्ग एव जिह्वामूलीयो भवति इति अर्थः। चेत् रामः करोति, अत्र लेखितुं न पारयामि, किन्तु प्रयासम् एकदा करोमि यदि शक्यते चेत्। न, अत्र न आयाति, स्लाइड् मध्ये न आयाति। रामः करोति अर्धविसर्गसदृशः भवति, तद् ज्ञातव्यम्। उपध्मानीयः, when visarga is followed by pa, pha letter, that same visarga will be known as upadhmaniya. यदा विसर्गात् परं पकारः अथवा फकारः आयाति, सः विसर्गः विसर्ग नोच्यते, सः विसर्ग एव उपध्मानीय इति शब्देन ज्ञायते, अर्धविसर्गसदृशो भवति। अष्टविधा विसर्गस्य नाम ऊष्मणः गति अस्माभिः दृष्टा। यदि अत्र प्रश्नाः सन्ति चेत् प्रष्टव्या, नो चेत् अग्रे सरामः। अस्ति वा किमपि प्रष्टव्यम्? अग्रे गच्छामः। अधुना कदाचित् मनसि प्रश्नः उदयात्, विसर्गस्य ओभावः अयं विसर्गस्य एव ओभावः इति कथं ज्ञातुं शक्यते? कदाचित् एवमपि उदाहरणं लभ्यते, गंगा प्लस उदकं, तत्रापि सन्धिकार्यम् इत्यादिकं सर्वं कृत्वा गंगोदकं तत्र ओभावः दृश्यते चेत् सः विसर्गस्य ओभावः वा अन्यस्य वर्णस्य ओभावः कथं ज्ञायते इति कृत्वा प्रश्नः तत्र उत्थापितः। ननु गंगोदकम् इत्यादिषु विसर्ग प्रसंगं विना संधौ सति ओभावः दृश्यते। गंगा प्लस उदकम् इति संधि इत्यादिकं कृत्वा विसर्ग प्रसंगः नास्ति, तथापि ओभावः दृश्यते चेत् कथं ज्ञायेत यत् अयम् ओकारः विसर्गस्य ऊष्मणः इति? अत्र गंगोदकम् अत्र अथवा एतादृशेषु उदाहरणेषु तत्र सः ओभावः विसर्गेण संजातः उथवा अन्य संधिना संजातः। कथं ज्ञातव्यम्? अयम् ओभावः वा विसर्गस्य ऊष्मणः ओभावः वा? पर्टिकुलरली उनका प्रश्न ऐसा है कि ओभाव तो बहुत संधि कार्य से होता है, गुणादेश करते तो भी ओ हो जाता है, तो हमें कैसे पता चलेगा कि ये विसर्ग का ओभाव हुआ है? तो उसके लिए श्लोक है, यद्योभाव प्रसंधानम उकारादि परम पदम स्वरांतम तादृशम विद्यात् अन्यद्व्यक्तमूष्मणः इति। तत्र पदच्छेदः एवं वर्तते, यदि ओभाव प्रसंधानम उकारादि परम पदम स्वरांतम तादृशं विद्यात् अन्यत् व्यक्तम ऊष्मणः। अर्थः सरलः वर्तते, अन्वयं पश्यामः। यदि
उकारादि परम पदम ओभाव प्रसंधानम तादृशम स्वरांतम विद्यात् एतावता एकः भाग यदन्यत् तदूष्मणः व्यक्तम् नाम किम् यदि किंचित पदम वर्तते यथा गंगा एतदेव उदाहरणं कंटिन्यू अग्रे नयामि गंगा उदकम् इति उदाहरणं स्वीकुर्वन्तु गंगा इति एकः शब्दः उदकम् इति अपरः शब्दः अत्र गंगा इति एकं पदं तस्मात् पदात् परम् उकारादि परं वर्तते उकारादि पदं परं वर्तते उदकम् इति उकारेण आरभ्यते अग्रिमं पदम् अत्र ओ भावः प्रसन्धानम् अस्ति आ प्लस उ तत्र ओ भवति किन्तु सः ओ भावः कीदृशः विद्यात् तादृशं स्वरान्तं विद्यात् नाम तत्र स्वरसन्धि ज्ञातव्यम् स्पष्टम् किन्तु एतद्व्यतिरिक्तं यदि तत्र शिवः प्लस विसर्ग शिव प्लस विसर्ग वर्तते तदा तस्य विसर्गस्य ओ भावः वर्तते सः तद् अन्यत् ऊष्मणः व्यक्तं ज्ञातव्यम् ऊष्मणः स्पष्टं ज्ञातव्यम् अधुना एतत् स्पष्टम् अत्र किमपि प्रष्टव्यम् अयं श्लोकः स्पष्टः वा तस्यैव विवरणम् अग्रे पुनः दीयते यत्र यस्मिन् पदे परं पदम् उकारादि भवेत् यथा उदकम् पुनश्च यदि ओभाव प्रसन्धानं स्यात् यदि तत्र सन्धिकार्यं कर्तव्यं चेत् ओकारात्मक सन्धिपरिज्ञानं भवेत् तत्र ओकारादि सन्धिपरिज्ञानं वर्तते तदा तादृशम् ओकारं स्वरान्तं नाम स्वरस्थानीयं स्वरान्तपदेन सह एकादेशजन्यं विद्यात् तत्र तु साक्षात् गुणादेशो वर्तते तादृशं विद्यात् स्वरान्तं विद्यात् ततः स्वरान्तं विद्यात् नाम किं पूर्वं पदं स्वरान्तं परं पदम् उकारादि इति कृत्वा तत्र सन्धिप्रकारः भवति ततः अन्यत् ततः भिन्नं यदि ओ भावः दृश्यते नाम यस्य पदस्य अन्ते अकार इत्यादिकं किञ्चित् अस्ति विसर्गः अग्रे वर्तते विसर्गस्य ओ यदि भवति यथा शिवो वन्द्यः अथवा शिवो अर्चः अत्र शिवः अ प्लस विसर्ग चेंजेस इनटू शिवो तथैव शिवः वन्द्यः इत्यत्र अपि शिव अकारः वर्तते वकार उत्तर पुनश्च अग्रे उकारः वर्तते सॉरी विसर्गः वर्तते तस्य विसर्गस्य उकारो भूत्वा ओ भावः वर्तते सः विसर्गस्य ओ भावः ज्ञातव्यः इति स्पष्टम् अस्ति अस्तु अधुना हकारः तैः किम् उक्तम् अष्ट उच्चारणस्थानानि उक्तानि पाणिनिना उरः कण्ठः इत्यादिकं सर्वम् उक्तम् वस्तुतः प्रश्नः एवं वर्तते अस्माकं लौकिकव्याकरणे व्यवहारे कण्ठात् आरभ्य एव वर्णानां स्थानम् उच्यते कण्ठादेव सर्वः नादः ध्वनिः बहिरायाति इति स्पष्टम् उच्यते किन्तु शंका एवं क्रियते भो भवान् पाणिनि भवान् कथं स्थानव्यवस्थानं तत्र उरः इत्यादीना उच्यते भवता नाम कण्ठाद् यदि वर्णानां निष्पत्ति भवति तर्हि उरः इति स्थानं किमर्थम् इन्क्लूड् कृतं समाविष्टम् इति प्रश्नः कथम उरः निवेश्य स्थानानाम अष्टकम परिगणितम सिंपल प्रश्न है वो बोलते हैं यदि सब वर्णों का उच्चारण कंठ से ही बाहर आता है कंठ से लेकर के बाहर आता है तो कंठ को लेकर के वर्णानाम क्या गणना करनी चाहिए वो उच्चारण स्थान की गणना करनी चाहिए आपने उरह इसकी भी गणना उच्चारण स्थानों में की तो वो कैसे तो उसके लिए उनका थोड़ा यहाँ विवरण देते हैं हकारं पंचमैर्युक्तम् युक्तम् अत्र टाइपो वर्तते निमिषम्
अंतस्थाभिश्च संयुतम। हाँ, हकारं पंचमैर्युक्तम् अंतस्थाभिश्च संयुतम्। अंतः अंतस्थाभिश्च संयुतम्। अंतस्थ निमेषमेकमात्र विसर्गः पुनः आवश्यकः भवति। यत्र यत्र टाइपो इत्यादिकं दृश्यते तत्र स्पष्टतया वक्तव्यं। मया लेखनवेलायां कदाचित् दोषः भवति। हम्म। हकारं पञ्चमैर्युक्तम् अन्तःस्थाभिश्च संयुतम् औरस्यं तं विजानीयात् कंठ्यमाहूरसंयुतम्। हकारस्य उच्चारण स्थाने इत्यादिकं विषये उच्यते। हकारं पञ्चमैर्युक्तम् अन्तःस्थाभिश्च संयुतम् औरस्यं तं विजानीयात् कंठ्यमाहूरसंयुतम्। हकारः द्विधा उच्यते। हकारः यदि संयुक्ताक्षरं वर्तते, नाम यदि सः हकारः पञ्चमैर्युक्त व्यञ्जनैः अथवा वर्णैः युक्तः भवति, अथवा अन्तःस्थाभिः वर्णैः सह युक्तः भवति, तदा सः हकारः उरस्यं विजानीयात्। सिंपल है। अत्र एवम् उच्यते यत् हकारः यः वर्तते सः हकारः यदा पंचमैः, नाम तत्र पंचम इति शब्देनापि णकार नकार तथा मकार एतैः युक्तः भवति। उदाहरणार्थं किं, हकार प्लस मूर्धन्य नकार। एकम् उदाहरणम् अस्ति नकारस्य। सर हाँ, ये थोड़ा मराठीत किंवा हिंदीत सांगता येईल का? हिंदी में बताता हूँ मैं सब। हिंदी हो जी, चालेल। बेसिकली वो बोल रहे हैं कि हकार जो होता है ना, हकार का उच्चारण स्थान दो प्रकार का है। एक है कंठ और एक है पूरह, हमारा वक्षस्थल। अभी कौन किसका पूरह है किसका कंठ है वो बता रहे हैं। जब हकार वर्ण के वर्ग के पांचवें अक्षर के साथ मिला हुआ है, मतलब क्या, ह प्लस म, ह प्लस मूर्धन्य न, ह प्लस म, यहां आने वाला जो ह है ना, यह ह इसका उच्चारण स्थान यहां कंठ न होते हुए इसका उच्चारण स्थान है पूरह। केवल इतना ही नहीं, ह प्लस य, ह प्लस र, ह प्लस ल, ह प्लस व, यहां आने वाला जो ह है उसका भी कंठस्थान न होते हुए उसका भी उच्चारण स्थान क्या है, पूरह है। तो यहां से लेकर के जो श्लोक है, हकारं पंचमैर, पंचमैर पंचम शब्द से नकार नकार तथा मकार इनका ग्रहण करना है। पांचवे, हर एक वर्ग का पांचवा अक्षर पंचम जिसको हम बोलते हैं, ठीक है। यदि हकार, यदि ह लेटर पांचवे वर्ण के साथ आता है या अंतस्थाभि ही संयुतम, अंतस्थ लेटर कौन कौन से हैं, य र ल व, इनको हम अंतस्थ बोलते हैं। तो इनके साथ यदि अकार आता है, यदि हकार का संयोग या हकार संयुक्त वर्ण होता है इनके साथ, इनके संयोग से, तो उस हकार का उच्चारण स्थान औरस्य मतलब उरह है। इतना क्लियर। औरस्यम तम विजानीयात, यहां तक क्लियर होना चाहिए अभी। और केवल ह यदि आ रहा है जिसमें किसी वर्ण के साथ उसका संयोग नहीं है, तब उसको हम क्या बोलेंगे, कंठम आहु असंयुतम। असंयुतम असंयुक्तम, जब वो हकार किसी भी वर्ण के साथ संयुक्त नहीं है, अकेला है, तो उसको क्या बोलेंगे हम, कंठ उसका उच्चारण स्थान होगा, कंठ उच्चारण स्थान उसका रहेगा। वही अभी क्लियर कर रहे हैं। पंचमई ही नाम यामंगणनम एतैहि युक्तम पुनश्च
अंतस्थाभिश्च संयुतम, अंतस्थ य र ल व एतैः संयुक्तम यद्भवति हकारः, तस्य हकारस्य उच्चारण स्थानम् अस्ति उरः। हकारम् उरस्यं निजानीयात्। स्पष्टम् एतत्। असंयुतम्, यदा हकारः असंयुतम् एकाकी वर्तते, संयोगः नास्ति, तदा तस्य उच्चारणस्थानं कण्ठ्यम् इति। अधुना स्पष्टं स्यात्। पुनः यदि स्पष्टं नास्ति चेत् पुनः अयम् एव प्रश्नः अत्र उपस्थापितः भाष्ये। ननु व्यवहारे कंठात् आरभ्य एव स्थान व्यवस्थानं लभ्यते। व्यवहार में लोग तो कंठ से ही उच्चारण स्थान मानते हैं। उरह, इसको तो कई कंठ, इनको तो उच्चारण स्थान मानते नहीं व्यवहार में। तो कथम उरह निवेश्य स्थानानाम अष्टकम परिगणितम। आपने पिछले श्लोक में वर्णानाम 8 प्रकार के उच्चारण स्थान आपने बताया, तो वहां कंठ, उरह, कंठ भी आपने इंक्लूड किया, उरह आपने इंक्लूड किया। जो उरह व्यवहार में है ही नहीं, उच्चारण स्थान मानते ही नहीं, तो आप इनको इंक्लूड कैसे कर रहे हो? तो उसके लिए उन्होंने दिया सूत्रम एकम एक देशीय मतेन अत्र आम्नातम आपिशल शिक्षा ग्रंथः एक पाणिनिना पूर्वम आपिशल इति एकः ऋषिः अभूत्। सः एवं वदति हकार ह प्लस विसर्जनीयौ, हकारः प्लस विसर्जनीयौ नाम द्विवचनं कृतं। हकारश्च विसर्जनीयश्च हकार विसर्जनीयौ कीदृशौ विजानीयात्? उरस्यौ इति एकेषाम्। तेषां मते हकारस्य उरः इति स्थानं वर्तते, विसर्गस्य अपि उरः इति स्थानं वर्तते। अभी देखो 2 प्रकार के मत आपको देखने को मिलेंगे। अभी कोई वैयाकरण या जो शिक्षा शास्त्रविद है वो बोलेंगे हकार का स्थान कंठ भी है और हकार का स्थान उरह हमारा वक्षस्थल भी है। लेकिन दोनों में अंतर क्या है? अंतर यही है, जब केवल हकार का उच्चारण होता है तब उसका स्थान कंठ है। जब वो हकार किसी अन्य वर्ण के साथ, किसी अन्य वर्ण के साथ मतलब यदि हकार य र ल व अथवा वर्ग का 5वां अक्षर जो होता है यमंगनम, उनके साथ यदि है तो उस हकार को हम कंठ नहीं बोलेंगे, उसको हम उरह बोलेंगे। उरह बोलेंगे मतलब उसका उच्चारण स्थान उर से होगा, वक्ष से होगा। क्लियर है? और इत्यत्रापि नैकमत्यम, वहां भी अभी एक ही निमेष बाकी है, मैं जल्दी जल्दी समाप्त करता हूँ। एतस्मिन् मनसि निधाय विभक्ति हकारमिति संयुक्ताक्षरेषु सर्वत्र हकारस्य पूर्ववर्तिता एव संस्कृते उपलभ्यते। जब जब ये न म य र ल व आदि संयुक्त वर्ण आते हैं तो हकार हमेशा पूर्व रहेगा। हाँ, लिखते समय भी हम ब्रह्म शब्द लिखते हैं, बहुत बार ब्रह्म में म पहले लिखते हैं, लेकिन वो गलत है। यहाँ स्पष्टतया बोलते हैं कि हकारस्य पूर्ववर्तिता एव संस्कृते समुपलभ्यते। हकार हमेशा पहले ही आएगा, उच्चारण करते समय भी हकार पहले ही आना चाहिए, ये नियम है। आई विल, हमारी जो रेगुलर वाली लिंक है मैंने डिस्क्रिप्शन बॉक्स में रखी है, ये श्लोक पूरा करके ही समाप्त करते हैं। ज्वाइन विद दैट लिंक। ओके।